श्री वाणी गिरिजाश्चिराय दधतो वक्षो मुखाङ्गेषु ये लोकानां स्थितिमावहन्त्यविहतां स्त्रीपुंसयोगोद्भवां ते वेदत्रयमूर्तयस्त्रिपुरुषाः सम्पूजिता वःसुरैः भूयासु पुरुषोत्तमाम्बुजभवः श्रीकन्धराः श्रेयसे। श्री वाणी गिरिजाश्चिराय दधतो वक्षो मुखाङ्गेषु ये लोकानां स्थितिमावहन्त्यविहतां स्त्रीपुंसयोगोद्भवां ते वेदत्रयमूर्तयस्त्रिपुरुषाः सम्पूजिता वःसुरैः भूयासु पुरुषोत्तमाम्बुजभवः श्रीकन्धराः श्रेयसे।